अथ 85तमः सर्गः। तस्य तद्वचनम् श्रुत्वा राघवः शोककर्षितः नोपधारयते व्यक्तम् यदुक्तम् तेन रक्षसा। ततो धैर्यमवष्टभ्य रामः परपुरञ्जयः विभीषणमुपासीनमुवाच कपि सन्निधौ नैरृताधिपते वाक्यम् यदुक्तम् ते विभीषण। भूयस्तच्छ्रोतुमिच्छामि ब्रूहि यत्ते विवक्षितम्। राघवस्य वचः श्रुत्वा वाक्यम् वाक्यविशारदः यत्तत्पुनरिदम् वाक्यम् बभाषेऽथ विभीषणः। यथा ज्ञप्तम् महाबाहो त्वया गुल्मनिवेशनम् तत्तथानुष्ठितम् वीरत्वद्वाक्यसमनन्तरम्। तान्यनीकानि सर्वाणि विभक्तानि समन्ततः विन्यस्तायूथपाश्चैव यथा न्यायम् विभागशः। भूयस्त्वमम विज्ञाप्यम् तच्छृणुष्व महाप्रभो। त्वय्यकारणसन्तप्ते सन्तप्तहृदया वयम् त्यज राजन्निमम् शोकम् मिथ्या सन्तापमागतम्। यदिदम् त्यज्यताम् चिन्ता शत्रुहर्षविवर्धिनी उद्यमः क्रियताम् वीरहर्षः समुपसेव्यताम्। प्राप्तव्या यदि ते सीता हन्तव्याश्च निशाचराः। रघुनन्दन वक्ष्यामि श्रूयताम् मे हितम् वचः। साध्वयम् यातु सौमित्रिर्बलेन महता वृतः निकुम्भिलायाम् सम्प्राप्तम् हन्तुम् रावणिमाहवे। धनुर्मण्डलनिर्मुक्तैराशीविषविशोपमैः शरैर्हन्तुम् महेश्वासो रावणिम् समितिञ्जयः। तेन वीरेण तपसा वरदानात् स्वयम्भुवः। अस्त्रम् ब्रह्मशिरः प्राप्तम् कामगाश्चतुरङ्गमाः। स एष किल सैन्येण प्राप्तः किल निकुम्भिलाम्। यद्युत्तिष्ठेत्कृतम् कर्म हतान् सर्वांश्च विद्धिनः। निकुम्भिलामसम्प्राप्तमकृताग्निम् च यो रिपुः त्वामाततायिनम् हन्यादिन्द्रशत्रोऽसते वधः। वरो दत्तो महाबाहो सर्वलोकेश्वरेण वै इत्येवम् विहितो राजन् वधस्तस्यैष धीमतः। वधायेन्द्रजितो राम सन्दिशस्व महाबलम् हते तस्मिन् हतम् विद्धि रावणम् स सुहृद्गणम्। विभीषणवचः श्रुत्वा रामो वाक्यमथाब्रवीत् जानामि तस्य रौद्रस्य मायाम् सत्यपराक्रमा। स हि ब्रह्मास्त्रवित्प्राज्ञो महामायो महाबलः करोत्यसंज्ञान् सङ्ग्रामे देवान् सवरुणानपि। तस्यान्तरिक्षे चरतः सरथस्य महायशः न गतिर्ज्ञायते वीरसूर्यस्येवाभ्रसम्प्लवे। राघवस्तु रिपोर्ज्ञात्वा मायावीर्यम् दुरात्मनः लक्ष्मणम् कीर्तिसम्पन्नमिदम् वचनमब्रवीत्। यद्वा नरेन्द्रस्य बलम् तेन सर्वेण संवृतः हनूमत्प्रमुखैश्चैव योधपैः सह लक्ष्मण। जाम्बवेनर्क्षपतिना सह सैन्येन संवृतः जहितम् राक्षससुतम् मायाबलसमन्वितम्। अयम् त्वाम् सचिवैः सार्धम् महात्मा रजनीचरः अभिज्ञस्तस्य मायानाम् पृष्ठतोऽनुगमिष्यति। राघवस्य वचः श्रुत्वा लक्ष्मणः स विभीषणः जग्राहकार्मुकः श्रेष्ठमन्यद्भीमपराक्रमः। सन्नद्धः कवची खड्गी सशरीवामचापभृत् रामपादावुपस्पृश्य हृष्टः सौमित्रिरब्रवीत्। अद्य मत्कार्मुकोन्मुक्ताः शराणिर्भिद्य रावणिम् लङ्कामभिपतिष्यन्ति हंसाः पुष्करिणीमिव। अद्यैव तस्य रौद्रस्य शरीरम् मामकाः शराः विधमिष्यन्ति भित्त्वा तम् महाचापगुणच्युताः। एवमुक्त्वा तु वचनम् द्युतिमान् भ्रातुरग्रतः स रावणिवधाकाङ्क्षी लक्ष्मणस्त्वरितम् ययौ। सोऽभिवाद्य गुरोः पादौ कृत्वा चापि प्रदक्षिणम् निकुम्भिलामभिययौ चैत्यम् रावणिपालितम्। विभीषणेन सहितो राजपुत्रः प्रतापवान् कृतः स्वस्त्ययनो भ्रात्रा लक्ष्मणस्त्वरितो ययौ। वानराणाम् सहस्रैस्तु हनूमान् बहुभिर्वृतः
विभीषणश्च सामात्यो लक्ष्मणम् त्वरितम् ययौ महता हरिसैन्येन स वेगमभिसंवृतः वृक्षराजबलम् चैव ददर्श पथिविष्ठितम् स गत्वा दूरमध्वानम् सौमित्रिर्मित्रनन्दनः राक्षसेन्द्रबलम् दूरादपश्यद्व्यूहमाश्रितम् स सम्प्राप्य धनुष्पाणिर्माया योगमरिन्दमः तस्थौ ब्रह्मविधानेन विजेतुम् रघुनन्दनः विभीषणेन सहितो राजपुत्रः प्रतापवान् अङ्गदेन च वीरेण तथा निलसुतेन च विविधममलशस्त्रभास्वरम् तद्ध्वज गहनम् महारथैश्च प्रतिभयतमम प्रमेय वेगम् तिमिरमिव द्विषताम् बलम् विवेश इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 85तमः सर्गः।